नियतिकृत नियम रहितां लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमा दधति भारती कवेर्जयति। रूपकालंकारस्य विचारः प्रवर्तते तत्र गतदिने निरंगरूपकस्य यत् शुद्धम उदाहरणं वर्तते तुरंगी वांगानि स्तिमितयति गीतध्वनिषु यत् इत्यादि उदाहरणं विचारितम् आसीत्। पुनः अग्रे इदमपि असूचि यत् निरंगम रूपकं मालारूपम् अपि भवति। यत्र एकस्मिन् आरोप विषये अनेके आरोपाः भवन्ति। एकस्मिन् उपमेये अनेकेषाम् उपमानानाम् आरोपाः भवन्ति। तत्र निरंगम इदं रूपकं मालारूपं भवति। तस्य उदाहरणं सौन्दर्यस्य तरंगिनी तरुणिमोत्कर्षस्य हर्षोद्गमः कान्तेः कारमन कर्म नर्मरहसाम् उल्लासनावासभुः विद्या वक्रगिरां विधेरनवधि प्रावीण्य साक्षात्क्रिया बाणाः पंचशिलीमुखस्य ललना चूड़ामणिः सा प्रिया। अत्र कश्चन नायकः स्वकीयां प्रियतमां परामृशति स्मरति। सा प्रिया या वर्तते सा कीदृशी अस्ति तर्हि अत्र प्रिया वर्तते उपमेयभूता। अस्याम् अनेके आरोपाः विधीयन्ते। प्रथमः आरोपः वर्तते एषा प्रिया सौन्दर्यस्य तरंगिनी वर्तते। सुन्दरतायाः नदी अस्ति। एवं प्रियायां सौन्दर्यतरंगिन्याः अभेदः आरोपितः। सौन्दर्यतरंगिणीत्वस्य सौन्दर्यनदीत्वस्य आरोपः वर्तते। यथा नद्यां जलं निरन्तरं प्रवहत् भवति। नद्याः उत्तरोत्तरं विस्तारः भवति। तथैव अस्यां सौन्दर्यस्य प्रत्यवयवं प्रवाहः वर्तते। अबाधितः प्रवाहः। विस्तारश्च सौन्दर्यस्य प्रतिक्षणं विद्यते। पुनः
अपरः आरोपः वर्तते तरुणिमोत्कर्षस्य तरुणिमा यः वर्तते तरुणस्य भावः तारुण्यं तस्य तरुणिमोत्कर्षस्य तरुणिम्नः उत्कर्षस्य हर्षोद्गमः वर्तते हर्षस्थानं हर्षोद्गमा भिन्ना वर्तते सा प्रिया तरुणिमा याः तरुणिम्नः उत्कर्षः निरन्तरं प्रवर्धमानः अस्ति पुनः एषा कान्तेः कार्मण कर्म वर्तते कांति या वर्तते अवयवगता या शोभा वर्तते तस्याः एषा मम प्रिया कार्मण कर्म वर्तते वशीकरण मंत्रः यह भवति तत्कार्मणम् उच्यते तस्य कार्मणस्य वशीकरण मंत्रस्य कर्म वर्तते सा प्रिया सम्यक् प्रयोगः वर्तते एषा प्रिया यथा कार्मण मंत्रः वशीकरण मंत्रः कंचित वशीकरोति तथा एषा मम प्रिया कांतिं वशीकरोति कार्मण मंत्रेण यथा सर्वे वशीभूता भवन्ति तथा कान्तिः अस्याः वशीभूता अस्ति अवयवगता कान्तिः वशीभूता वर्तते एषा मम प्रिया कार्मण कर्मा भिन्ना वर्तते कार्मण कर्मणः अभेदः अत्र आरोपितः एवं नर्मरहसाम् उल्लासना वासभूः वर्तते नर्म शब्देन क्रीडा यत्र विवक्षिता यानि नर्माणि भवन्ति विविधाः क्रीडाः सन्ति तेषां रहसां रहस शब्दः रहस्यपरः तर्हि नर्मरहसां नानाक्रीडारहस्यानाम् एषा या वर्तते उल्लासना विजृंभणम् उल्लासनम् तस्याः आवास भूमिः वर्तते अस्यां मम प्रियायां विविधानां रहस्यभूतानां क्रीडानाम् आवासः वर्तते अत्र नर्मरहसाम् आवास भूत्वस्य आवासस्थलस्य गृहस्य आरोपः वर्तते एषा मम प्रिया नर्मरहसां या उल्लासना
उत्पादना विजृंभणा तस्याः या आवासभूः तया आवासभुवा अभिन्ना अस्ति। एषा मम प्रिया वक्रम वदति। तो वक्रगिराम वक्रोक्तीनाम एषा विद्या वर्तते। चमत्कारिणी उक्तिः प्रसिद्धाभिधान व्यतिरेकिनी चमत्कारिणी उक्तिः वक्रोक्तिः अस्ति। तर्हि वक्रगिराम नाना वक्रोक्तीनाम एषा विद्या वर्तते। विद्यया अभिन्ना अस्ति। वक्रोक्ति वाक् कथम वक्रोक्ति कथम वक्रोक्ति प्रयोज्या काः काः वक्रोक्तयः भवन्ति। अस्य ज्ञान साधन भूताया विद्या वर्तते। सा विद्या वक्रोक्ति विद्या। तो वक्र गिर विद्या अभिन्ना वर्तते। विद्यया अभिन्ना वर्तते मम प्रिया। एवं वक्रोक्ति वाग विद्यात्वस्य अस्याम् आरोपः वर्तते। पुनः इयं विधेः विधातुः अनवधि प्रावीण्य साक्षात् क्रिया वर्तते। विधातुः अनवधिः अनवधि न अवधिः सीमा यस्य तत् अनवधि यत् वर्तते प्रावीण्यम् निर्माण कौशलम तस्याः साक्षात्कारः वर्तते। साक्षात् क्रिया साक्षात्कारः वर्तते मम प्रिय एषा प्रिया। अत्र विधेः नाना प्रावीण्यानि अवलोकयितुं शक्यन्ते। प्रत्यंगम कि कथम प्रत्यंगम सौंदर्यपूर्णं रमणीयं रचितं वर्तते। अनवधि प्रावीण्य साक्षात्कारः यः वर्तते तस्य अभेदः अस्यां प्रियायाम् आरोपितः। विधि संबंध्यनवधि प्रावीण्य साक्षात् क्रिया भिन्ना वर्तते सा प्रिया। एवं पंचशिली मुखस्य पंचशिली मुखाः बाणाः यस्य सन्ति तस्य पंचशिली मुखस्य कामदेवस्य बाणाः वर्तते सा प्रिया। कामदेवस्य ये पंचबाणाः प्रसिद्धाः अरविंदमशोकं च च्यूतं च नवमल्लिका नीलोत्पलं च पंचैते पंचबाणस्य सायकाः। पंचापि बाणाः एषा प्रिया वर्तते। कामदेव पंचबाणा भिन्ना एषा प्रिया वर्तते। एवं ललना चूड़ामणिः वर्तते। ललनानां चूड़ामणिः शिरोभूता
यथा चूड़ामणिः शिरसि धार्यते तथा एषा वर्तते। अत्र वर्णनीया एका एषा नायिका अस्ति। तस्यां विविधानां पदार्थानां आरोपः अस्ति। सौन्दर्यतरङ्गिन्याः तरुणिमोत्कर्ष हर्षोद्गमस्य कान्ति कार्मण कर्मणः नर्मरः समुल्लासना वासभुवः वक्रोक्ति विद्यायाः विधि संबंध्यनवधि प्रावीण्य साक्षात्क्रियायाः काम पंचबाणानां च अभेदः एकस्यां प्रियायां वर्णितः वर्तते, आरोपितः वर्तते। अतः अत्र निरंगम मालारूपकम वर्तते। निरंगम मालारूपकम यतो हि अत्र यावन्तः पदार्थाः आरोपिताः तेषाम् अंगानाम् आरोपः नास्ति, केवलानाम् अवयविनामेव आरोपः। यथा बाणानाम् आरोपः बाणस्य अवयवाः ये भवन्ति तेषाम् आरोपः नास्ति। अतः निरंगम रूपकम वर्तते। एवं निरंगम रूपकम शुद्धम भवति यत्र एकस्मिन् उपमेये प्रकृते केवलस्य एकस्य एव अवयविनः आरोपः भवति। यथा पूर्वस्मिन् श्लोके प्रेमलतिकाम् इत्यत्र प्रेम रूपे एकस्मिन् वर्णनीये उपमेये लतिकायाः अभेदः वर्णितः वर्तते। अत्र तु एकस्यां नायिकायां तरंगिणी प्रभृतीनां नाना पदार्थानां अभेदः आरोपितः अस्ति। एवं निरंगम रूपकम द्विविधं भवति, शुद्धं मालारूपं च। तृतीयं रूपकं वर्तते परंपरितं रूपकं, यत्र आरोपानां परंपरा भवति। अत्र आरोपानां मध्ये अथवा आरोपयोः मध्ये कार्यकारण भाव रूपा परंपरा भवति। एकः आरोपः अपरस्य आरोपस्य कारणं भवति। एकः आरोपः कारणम्, अपरः आरोपः कार्यं भवति। एकः आरोपः उपपादकः भवति, अन्यः आरोपः उपपादकः भवति। अतः कार्यकारण भावरूपा परंपरा
अस्मिन् रूपके संजाता, अतः इदं रूपकं परम्परितम् उच्यते। परंपरा संजाता अस्य तारकादित्वात् अत्र इतच प्रत्ययः व्याख्यातः व्याख्याकृद्भिः। परंपरित रूपकस्य स्वरूपं वदति। नियतारोपणोपायः स्यादारोपः परस्यजः। नियतारोपणोपायः इति पदस्य अनेकधा व्याख्यानम् अस्ति, किन्तु अत्र तस्य निष्कर्षः प्रतिपाद्यते। यत्र नियतस्य आरोपणस्य, नियत शब्देन यत्र वर्णनीयः विवक्षितः कैश्चित् व्याख्याकृद्भिः, वर्णनीयतया नियतं यत् वर्तते, तो नियतं यत् वर्तते आरोपणम्, आरोपः। तो नियतं च इदम् आरोपणम् नियतारोपणम्। तस्य नियतारोपणस्य अवस्यारोपणस्य यः उपायः वर्तते, कः परस्य अन्यस्य पदार्थस्य यः आरोपः नियतारोपणस्य अवस्यारोपस्य उपायः भवति, कारणं भवति। तत् यत्र तत्परंपरितं, परस्य यः आरोपः नियतारोपणस्य उपायः स्यात्, तत् नियतारोपणस्य उपायभूतः आरोपः परंपरितम् उच्यते। अत्र वाचकं यत् पदं भवति आरोप विषयस्य आरोप्यमानस्य च। आरोप विषयः वर्तते उपमेयः, आरोप्यमानः वर्तते उपमान पदार्थः। यत्र एकेनैव पदेन आरोप विषयस्य आरोप्यमानस्य च उपस्थितिः भवति, बोधः भवति। अर्थात यत्र एकः एव शब्दः आरोप विषयम् उपमेयम् आरोप्यमानम् उपमानं च पदार्थं बोधयति। तत्र श्लिष्ट परंपरितम् उच्यते। अतः उच्यते वाचके श्लिष्टे आरोप विषयस्य आरोप्यमानस्य च वाचकं पदं यदि श्लिष्टं भवति, श्लेषयुक्तं भवति, श्लेष शब्दस्य योगार्थः वर्तते
भिन्नयोः द्वयोः संयोगः। तत्र अनेकार्थकः एकः शब्दः भवति। तस्मिन् शब्दे द्वयोः अर्थयोः सम्बन्धः भवति। अर्थात एकस्य शब्दस्य द्वाभ्यां अर्थाभ्यां सम्बन्धः भवति। यथा एकं वृन्तं भवति, तस्मिन् वृन्ते एकस्मिन् गुच्छे कदाचित् द्वे फले संयुक्ते भवतः, तथा एकस्मिन् शब्दे एकस्मिन् शब्दरूपे वृन्ते द्वौ अर्थौ सम्बद्धौ भवतः। द्वौ इति उपलक्षणं वर्तते। तत्र नाना अर्थाः अपि भवन्ति। यथा हरिशब्दः, तर्हि हरिशब्दरूपे वृन्ते नाना विष्णु शक्रादयः अर्थाः संयुक्ताः भवन्ति। एकस्मिन् शब्दे अल्पं चेत् द्वयोः अर्थयोः संयोगात् श्लेषः यत्र भवति, संयोगः भवति, तत्पदं श्लिष्टम् उच्यते। अर्थद्वय संयोगवान्, अर्थद्वय संबंधवान् शब्दः। अथवा एकं दर्शनं वर्तते, शब्द भेदात् अर्थ भेदः भवति। यथा मानसम् इति एकं पदं वर्तते। मानस इति शब्दः अस्ति, तस्य मनोरूपेण अपि अर्थेन संबंधः वर्तते, एवं सरोविशेष रूपेणापि अर्थेन संबंधः वर्तते। मानसं मानससरः उच्यते। मानससरः, यस्य हिंदी भाषायां मानसरोवर इति उच्यते, मानससरोवरः अस्ति। तर्हि मानस इति यः वर्तते शब्दः, तत्र मनोरूपस्य अर्थस्य सरोवर विशेष रूपस्य अर्थस्य च श्लेषः वर्तते। एवं शब्दभेदेन अर्थभेदः, सकृदुच्चारितः शब्दः सकृदेवार्थं गमयति इति सिद्धान्तस्य स्वीकारेण मनोरूपस्य अर्थस्य वाचकः मानस शब्दः भिन्नः वर्तते। सरोवर रूपस्य अर्थस्य वाचकः मानस शब्दः भिन्नः अस्ति। अर्थभेदात् शब्दभेदः। किन्तु द्वयोः मानस शब्दयोः आनुपूर्वी एका एव वर्तते। अतः भिन्नयोः शब्दयोः
यः भेदः भवति स भेदः आनुपूर्व्याः एकत्वेन अपहनुतः भवति, प्रच्छादितः भवति। अतः श्लेषालंकार प्रकरणे बहुधा विचारः कृतः वर्तते। श्लेषस्य प्रकरणे एव मम्मटेन उक्तम् कि यत्र अनेके शब्दाः अर्थभेदात् भिन्नाः शब्दाः स्वकीयं भिन्नं स्वरूपम् अपहनुवते आच्छादयन्ति, तत्र श्लेषः अपहनवः एव भेद स्वरूपस्य स्थगनम् एव तत्र श्लेष शब्देन उक्तम्। यद्भवतु अत्र द्वयोः अर्थयोः अथवा द्वयोः शब्दयोः श्लेषः स्वीकरणीयः, तर्हि आरोप विषयस्य आरोप्यमानस्य च वाचकः यत्र श्लिष्टः शब्दः भवति, एकः नानार्थकः शब्दः भवति, तत्र श्लिष्ट परम्परितं भवति। किन्तु वाचके भेदभाजि सति भेदं भजते इति भेदभाग तस्मिन् सति, अर्थात वाचके भेदके सति भिन्ने सति। यत्र आरोप विषयस्य वाचकः शब्दः भिन्नानुपूर्वीकः भिन्नः, आरोप्यमानस्य च वाचकः शब्दः भिन्नानुपूर्वीकः भिन्नः, तत्र अपि परम्परित रूपकम् उच्यते। तस्य नाम अश्लिष्ट परम्परित रूपकम् भवति। एवं यत्र एकः आरोपः कश्चन आरोपः नियतस्य आरोपणस्य उपायः भवति, द्वयोः आरोपयोः मध्ये कार्यकारणभावः भवति, तत्र परम्परित रूपकम् भवति। तत्र श्लिष्ट परम्परितस्य उदाहरणं वर्तते। विद्वन्मानस हंस वैरिकमला संकोच दीप्तद्युते दुर्गा मार्गण नीललोहित समित स्वीकार वैश्वानर सत्य प्रीति विधान दक्ष विजय प्राग्भाव भीम प्रभो साम्राज्यं वरवीर वत्सर सतम वैरिंच मुच्चैः क्रियाः। अत्र कश्चित् कस्यचन वरवीरस्य श्रेष्ठवीरस्य दीर्घायुष्यं कामयते। यह कविः दीर्घायुष्यं कामयते, स वरं श्रेष्ठं वीरं प्रति कथयति, हे वरवीर त्वं वत्सर शतं यावत् वर्षाणां शतं यावत् साम्राज्यं क्रियाः, साम्राज्यस्य उपरि शासनं कुरु,
कुर्याः न मानवं वत्सरशतं न मानवीयं वत्सरशतम् अपितु वैरिञ्चम्। विरिञ्चस्य अथवा विरिञ्चेः ब्रह्मणः यह भवति वत्सरः वर्षः तस्य वर्षस्य वत्सरस्य शतम्। ब्रह्मणः वर्षः अतीव दीर्घः इति पुराणादौ गणना कृता वर्तते कि ब्रह्मणः एकस्मिन्नेव अहनि 14 मनवः न जाने कियन् सहस्राणि महायुगानि भवन्ति। ब्रह्मणः वत्सरशतम् अभिव्याप्य त्वं साम्राज्यं क्रियाः। वरवीर इति संबुद्धि पदं वर्तते। वरवीर पदवाच्ये संबोधनीये कस्मिंश्चित् सूरे उपमेयभूते अत्र उपमानानाम् आरोपाः सन्ति। तत्र प्रथमः आरोपः वर्तते विद्वन्मानस हंस। अत्र वरवीर पदवाच्ये राजनि श्रेष्ठे सूरे हंसस्य अभेदः आरोपितः वर्तते। हंसारोपः वरवीरे कृतः हंसाभेदः आरोपितः। किंतु स हंसः कः वर्तते तो उच्यते विद्वन्मानस हंस। अत्र मानस पदं श्लिष्टं तो विदुषां मानसम् इति विद्वन्मानसम् विद्वन्मनः। विदुषां मनः यत् वर्तते तत् अत्र आरोप विषयः अस्ति। विदुषां मनः यत् वर्तते तन्मनः मानसम् अस्ति। मानस सरोवरः अस्ति। स्वच्छत्वात् विदुषां मनः यथा निर्मलं तथा निर्मलं भवति विद्वन्मनः यथा मानस सरोवरः। तर्हि एवं जातं विद्वन्मानसम् एव मानसम्। विद्वन्मानसम् एव विद्वन्मनः एव वर्तते मानसं मानस सरोवरः। मानस सरोवराभेदः विद्वन्मानसे आरोपितः वर्तते। विद्वन्मनः मानस सरोवरा भिन्नम् अस्ति। अत्र विद्वन्मनः आरोप विषयः उपमेयभूतः अस्ति। उपमेयभूतं वर्तते विद्वन्मनः। अत्र मानस सरोवरः यः वर्तते उपमानभूतः तस्य आरोपः
कृतः वर्तते। एवं विद्वन् मनोरूपं यत् वर्तते मानसं मानस सरोवरः तस्य हंसः त्वम् असि। यथा हंसः मानस सरोवरे निवसति तथा त्वं विदुषां मनसि निवससि। यतो हि विद्वांसः त्वया आद्रियन्ते सन्मान्यन्ते। सर्वे विद्वांसः त्वां निर्मलेन मनसा धारयन्ति। हंसाधिकरणत्वं यथा मानसे वर्तते मानस सरोवरे वर्तते तथैव त्वदधिकरणत्वं विद्वन्मनसु अस्ति। अत्र राजनी हंसाभेदः आरोपितः। तर्हि हंस यदि राजा हंसः अस्ति तर्हि हंसस्तु क्वचन सरोवरे भवति। तर्हि तादृशः कश्चन पदार्थः कल्पनीयः यत्र सरोवरत्वस्य आरोपः भवेत्। तर्हि विद्वन्मनः सरोवरत्वेन कल्पितः अत्र वर्तते। राजनी हंसाभेदारोपः विद्वन्मनसि मानस सरोवराभेदा रूपस्य उपायः वर्तते, कारणं वर्तते। अतः नियतः यः वर्तते वरवीरे हंसाभेदस्य आरोपः तस्य निमित्तं विद्वन्मनसि मानस सरोवरारोपः वर्तते। हंसारोपस्य वस्तुतः साधकं वर्तते विद्वन्मनसि मानसारोपणं मानस सरोवरारोपणं। यावत् मानस सरोवरारोपणं विद्वन्मनसि न क्रियते तावत् वरवीरे राजनी हंसारोपः हंसत्वारोपः वा न संगतः वर्तते। एवं अत्र हंसारोपः सरोवरारोपस्य कार्यं भवति। तर्हि उभयथापि व्याख्यातुम् अत्र शक्यते। विविधा व्याख्या कृता वर्तते। एकः आरोपः अपरस्य आरोपस्य कारणं भवति। विद्वन्मानसं यदि मानस सरोवरः उच्यते तर्हि मानस सरोवरे कश्चन प्रकृतः हंसः स्थापनीयः। स हंसः राजा वर्तते। एवं अत्र मानसपदेन विद्वन्मनोरूपस्य आरोप विषयस्य मानस सरोवर रूपस्य
आरोप्यमानस्य च बोधः भवति। अतः श्लिष्टं परम्परितं रूपकं वर्तते। पुनः अपरं वर्तते वैरिकमला संकोच दीप्तद्युते। हे राजन, त्वं दीप्तद्युतिः असि। दीप्तद्युतिः सूर्यः असि। सूर्याभिन्नः त्वं हे सूर्याभिन्न वरवीर। वत्सरशतं वैरिञ्चं साम्राज्यम् उच्चैः क्रियाः। सूर्यः किं करोति? कमलानि विकासयति। सूर्यः कमलानि विकासयति। भवान् किं करोति? शत्रूणां या वर्तते कमला लक्ष्मी, तां कमलां संकोचयति भवान्। युद्धे जयं प्राप्य शत्रूणां श्रियः हरणं करोसि, येन शत्रुकमलायाः संकोचः भवति। अत्र वैरिकमला संकोच दीप्तद्युते, तत्र राजपक्षे अर्थ भविष्यति वैरिणां शत्रूणां या वर्तते कमला लक्ष्मी, तस्याः यः संकोचः। तो एकः अर्थः वैरिकमलायाः संकोचः, वैरिकमला संकोचः। शत्रुश्री संकोचः राज्ञा क्रियते। किंतु दीप्तद्युतिः यः वर्तते सूर्यः, स किं करोति? स कमलानां असंकोचं करोति। अतः दीप्तद्युतिः भविष्यति वैरि कमलानां असंकोचे दीप्तद्युतिः। एवं कमला संकोच इति पदे श्लेषः वर्तते। अयं श्लेषः सभंगश्लेषः उच्यते, यत्र अर्थान्तरकरणे शब्दस्य स्वरूपं भिद्यते, तत्र सभंगश्लेषः। यथा अत्रैव राजपक्षे अर्थ भविष्यति कमलायाः संकोचः, कमला संकोचः। किंतु सूर्यपक्षे कमलानां असंकोचः, कमला संकोचः। शब्दः भिद्यते, तत्र कमलपदं भिन्नं वर्तते, असंकोच पदम् अस्ति। पूर्वं तु कमला शब्दः अस्ति, पुनः संकोच शब्दः अस्ति। अत्र सभंगश्लेषे नाना शब्दानां जतुकाष्ठन्यायेन श्लेषः भवति। यथा जतुना लाक्षया अनेकानि काष्ठानि संश्लिष्टानि भवन्ति,
तो जतु काष्ठ न्यायेन सभंगश्लेषे नाना शब्दानां नाना नानानुपूर्विकानां शब्दानां श्लेषः भवति इत्यपि एकं मतं वर्तते। तर्हि अत्र कमलासंकोचः एव कमलासंकोचः, कमलायाः संकोचः यः वर्तते तस्मिन् लक्ष्म्याः संकोचे कमलानाम् असंकोच पदार्थः यः वर्तते तस्य अभेदः आरोपितः वर्तते। बोधः भविष्यति पंकजा संकोचा भिन्नः वर्तते कमला संकोचः। एवं लक्ष्मी संकोचे कमल विकासस्य आरोपः कृतः वर्तते। सूर्यपक्षे कमला संकोच इत्यस्य अर्थः कमल विकासः। तर्हि कमल विकासा भिन्नः यः वर्तते श्री संकोचः तत्र भवान् दीप्तद्युतिः सूर्यः वर्तते। अत्र शंका भवति यत् अत्र रूपकं तु तत्र भवति यत्र उपमानोपमेययोः सादृश्यं भवति, किन्तु अत्र तु राजा कमला श्री संकोच करः वर्तते। श्रियः वैरीणां श्रियः संकोचयति, सूर्यः तु कमलानि विकासयति। एकः संकोचं करोति, अपरः पदार्थः विकासयति। तर्हि तु अत्र वैधर्म्यं वर्तते। राजनी कमलायाः संकोचः अस्ति, एवं सूर्ये तु कमलानाम् असंकोचः विकासः वर्तते। तर्हि समानधर्मत्वाभावात् अत्र कथं रूपकम् इति शंका जागर्ति। किन्तु यत्र पूर्वमपि प्रतिपादितम् आलंकारिकानां समयः वर्तते सिद्धान्तः। एक शब्द बोध्ययोः अर्थयोः अभेदः स्वीकृतः भवति। एक पदोपात्तत्वं समानानुपूर्वीक शब्द बोध्यत्वं तत्र यत्र द्वयोः अर्थयोः भवति तत्र अभेदः। अतः यत्र कमलायाः संकोचस्य कमलानाम् असंकोचस्य च बोधः कमला संकोच इति एकेनैव शब्देन भवति। अतः कमला संकोच इति पदस्य एकत्वेन अत्र भिन्नयोः अपि अर्थयोः अभेदः स्वीक्रियते। तर्हि आहार्यः अभेदः भवति
पंकज विकासाभिन्नः यह वर्तते श्रीसंकोचः तत्र भवान् दीप्तद्युतिः असि। एवं सूर्यपक्षे भविष्यति श्रीसंकोचाभिन्नः यः वर्तते पंकज विकासः स सूर्ये वर्तते। एवं द्वयोः पदार्थयोः अत्र अभेदः। शब्दः यदि एकः भवति तदा शब्दरूपम् अपि साम्यम् आश्रित्य उपमारूपकादयः अलङ्काराः स्वीक्रियन्ते आलङ्कारिकैः। अतएव उक्तम् अस्ति महाभारतम् नाकमण्डलम् इव वर्तते। महाभारत ग्रन्थः यः अस्ति स स्वर्ग इव अस्ति। तत्र उक्तं सुपर्वालंकृतम्। सुपर्वालंकृतं महाभारतम् नाकमण्डलम् इव विद्यते। अत्र सुपर्वालंकृतम् इत्यत्र श्लेषः। महाभारतम् शोभनैः अष्टादशभिः पर्वभिः आद्यादिनामकैः पर्वभिः अलंकृतं भवति। शोभनैः पर्वभिः अलंकृतम् अस्ति। नाकमण्डलं स्वर्गः वर्तते। असौ स्वर्गः सुपर्वभिः देवैः अलंकृतं वर्तते। अत्र अर्थगतं साम्यं नास्ति अर्थस्य भिन्नत्वात्। अतः यत्रापि तथा स्वीक्रियते सुपर्व शब्दवाच्यत्वम् उभयत्र वर्तते। अतः बोधः भवति यत् महाभारतं देवाभिन्न शोभन पर्व युक्तं वर्तते। पुनश्च नाकमण्डलं शोभन पर्वाभिन्न देवालंकृतं वर्तते। अत्र शब्दरूपः अपि धर्मः स्वीक्रियते मतान्तरे। तो उपमा समुच्चयादयः अलङ्काराः शब्दमपि साम्यम् आश्रित्य भवतः और अर्थे यदि साम्यं संपादनीयं तर्हि एकपदोपस्थाप्यत्वम् आदाय द्वयोः अर्थयोः श्लेषभित्तिकः अभेदाध्यवसायः स्वीक्रियते। अतः अत्रापि वैरिकमला कमला संकोच पदेनैव द्वयोः अर्थयोः उक्तत्वात् अत्र अभेदः स्वीक्रियते। तो कमलायाः संकोचः एव कमलानाम् असंकोचः वर्तते इति वृत्तौ उक्तम्। एवं मानसम् एव मानसम् अस्ति, मानस सरोवरः अस्ति। कमलायाः संकोचः एव कमलानाम् असंकोचः वर्तते। तत्र दीप्तद्युते राजनी सूर्याभेदः आरोपितः। तर्हि सूर्याभेदः यदि आरोपितः तर्हि सूर्यः कमलानि विकासयति। तव एष राजा किं करोति? तर्हि उक्तं कि सूर्यः श्रीसंकोचाभिन्नं कमल विकासं करोति।
राजा कमल विकासा भिन्नम वैरी श्री संकोचम करोति। अत्र कमलायाः कमला संकोच रूपे उपमेये कमला संकोच रूपस्य उपमानस्य पंकज विकासस्य यः आरोपः वर्तते असौ आरोपः राजनि सूर्यत्वारोपस्य निमित्तं वर्तते। एवमादि बहुत्र बहु विचारितं वर्तते। अद्य समयः जातः, विषयः एव तादृशः आगतः, अतः अलङ्कारशास्त्रीयः यः समयः असौ अत्र प्रतिपादितः। पुनः अपरस्मिन् दिने शिष्टः पद्यांशः विचारयिष्यते। अद्य एतावदेव।